लेखा पुरुषः सहस्राक्षः सहस्रपात सर्वो व्यग्रो सर्वतिस्पृतवात्यतिष्ठद्दशाङ्गुलां वा पुरुष एवेदग्ं सर्वैर्यदभूतं यच्च भाव्यम् ृतत्वशेषानो जदान्नेनातिरोहति एतावानस्य महिमातोज्यायांश्च पूरुखः आदोस्य विषवा भूतानि त्रिपादस्यामृतान् देवे त्रिपादूर्ध्व उदैत् पुरुखः पादोषेहा भवत् पुनः ततो विखवाङ्गत्रावत्साशनानशने अभि ततो विराट जायत विराजो अधिपूरुखः स जातो अत्यरित्या तपश्चाद्भूमिमथो पुरः तस्माद्यग्नाः सर्वहूतः सम्भृतम् प्रखदास्यम् पशुस्तांश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्माद्यग्नाः सर्वहूत रचः सामानि जग्निरे छन्दाकोशे जग्निरे तस्माद्यजस्तस्मादजायत तस्माद्दशवा अजायन्त जे केचो भयादतः गावोह जगनिरे तस्माच्चाता अजावयः तै यगनं बरहिखि प्रोक्षन् पुरुखं जातमग्रुतः तेन देवा अयजन्त साध्यारेखयश्च जे चत्पुरुखम् यदधुः कतिधाव्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीद्बाहूराजन्यः क्रतः ऊरु तदस्य यद्वैश्यः पदव्याघ्रो शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्ने